ईपीजी पाठशालायां भवतां स्वागतं व्याहरामि। अहं पंकजकुमार व्यासः हरियाणा संस्कृत विद्यापीठ बगोलायां व्याकरण विभागे सहायकाचार्यरूपेण नियुक्तोऽस्मि। तत्र अध्यापयामि। अद्य भवतां कृते समासान् अधिकृत्य ये पाठाः अस्माकं प्रचलन्ति, इतः प्राक् 6 पाठाः समाप्ताः। अयं 7मः पाठः भवति द्वन्द्वसमासविषये। द्वन्द्वसमासमधिकृत्य अद्य अहम् अध्यापयिष्यामि भवतां कृते। तत्र इतः प्राक् बहुव्रीहिसमासम् अधिकृत्य पठितमासीत् पूर्वस्मिन् पाठे। अधुना अस्मिन् पाठे नाम द्वन्द्वसमासनामकः अयं पाठः वर्तते। अत्र अस्माभिः द्वन्द्वसमासविषये अधीयते। द्वन्द्वसमासः चार्थे द्वन्द्वः इति सूत्रेण विधीयते। एवञ्च अत्र पाठे मुख्यांशाः ये भवन्ति ते द्वन्द्वसमासविधायकं सूत्रं नाम द्वन्द्वसंज्ञा केन उक्ता चार्थे द्वन्द्व इति सूत्रेण तदर्थः अत्र परिशील्यते। तद्विषये विचारः क्रियते अत्र अस्माभिः। एवमेव चार्थाः के, उभयपदार्थ प्रधानः अयं समासः भवति। तत्र केचन विशेषाः सन्ति, तान् विशेषान् अधिकृत्य वयं विस्तरेण अस्मिन् पाठे पठिष्यामः। तत्र चार्थे द्वन्द्वः इति सूत्रेण या द्वन्द्वसंज्ञा उक्ता, तत्र चार्थाः नाम समुच्चय, अन्वाचय, इतरेतरयोगद्वन्द्वः, अनन्तरं समाहारश्च। समुच्चय इत्यस्य उदाहरणं भवति ईश्वरं गुरुं च भजस्व, नाम परस्परनिरपेक्षस्य अनेकस्य एकस्मिन् अन्वयः इति समुच्चयः इत्युच्यते। नाम चार्थाः 4 भवन्ति, समुच्चय, अन्वाचय, इतरेतर योग समाहारश्च इति। तत्र समुच्चयः इति यदुच्यते ईश्वरं गुरुं च भजस्व इति संक्षेपेण अधुना उपोद्घाते एतत् सर्वं निरूपयामि। चार्थविषये पुनः विस्तरेण तत्र प्रतिपादयिष्यामि। ईश्वरं गुरुं च भजस्व इत्यत्र भजनक्रियायाम् ईश्वरस्य गुरोश्च परस्परनिरपेक्षत्वम् अस्ति। तयोः एकत्र क्रियायाम् अन्वये कृते सति तत्र समासः नोक्तः। एवमेव अन्वाचयः इत्युक्ते एकतरस्य कस्यचित् तत्र आनुषङ्गिकत्वं भवति। यथा भिक्षामट गां च आनय इत्यत्रापि समासः नैव विधीयते। कुतः इत्युक्तौ भिक्षामट इति प्रधानक्रिया तत्र उच्यते, भिक्षाटनं। गां च आनय इत्युक्ते गवानयनं तावत् प्रधानं नास्ति, तत्तावत् गौणं। यदि भिक्षाटनसमये गौः लब्धा चेत् आनीयताम् इत्यर्थः तत्र अभिप्रेतः। तस्मात् तत्र एकस्य नाम एकतरस्य कस्यचित् अन्यतरस्य आनुषङ्गिकत्वम् अस्ति। अतः आनुषङ्गिकत्वेन यदा एकतरस्य अन्वयः भवति तदानीम् अन्वाचयः इत्युच्यते। इतरेतरयोगद्वन्द्वः इति यदा उच्यते इतरेतरयोगः इति, तदानीं द्वयोः नाम इतरेतर परस्परम् इतरस्य इतरस्मिन् तथा अन्वयः तादृशरीत्या उभयोः प्राधान्यं यत्र भवति। यथा धवखदिरौ छिन्दी, धवश्च खदिरश्च इति चकारद्वयेन उभयोः परस्पर एकक्रियायाम् अन्वयः वर्तते। समानतया च तत्र सापेक्षत्वम् इत्यपि तत्र निरूपणाय चकारद्वयमभिप्रेतम् इति विस्तरेण पुनः प्रतिपादयिष्यामि। एवमेव समाहारो नाम समूहः। यथा संज्ञापरिभाषं, संज्ञा च परिभाषा च संज्ञापरिभाषम् इति। तत्र समाहारे एकवत्वं नपुंसकत्वं च उत्सर्गतया भवति इति तत्र नियमः कल्पितः। तत्सर्वम् एवमेव एतत् सर्वं चार्थाः के भवन्ति एतत् उक्त्वा तदनन्तरं द्वन्द्वसमासघटितान् विशेषान् तत्र द्वन्द्वे पूर्वनिपातनियमाः केचन उक्ताः। कस्य कस्य पूर्वनिपातः कर्तव्यः द्वन्द्वे घि इत्यादि सूत्रैः। अल्पाचतरं, द्वन्द्वे घि, एवं अन्यानि अपि सूत्राणि वर्तन्ते। अभ्यर्हितं च इत्यादि वार्तिकान्यपि सन्ति।
पूर्वपद पूर्वनिपातार्थं तत्र नाम कस्य पदस्य पूर्वनिपातः कर्तव्यः इत्यर्थे। द्वन्द्वसमासे उभयपदार्थप्रधानः भवति इत्युक्तं खलु। अनन्तरं तत्र इतोपि यानि कानिचन कार्याणि मध्ये उक्तानि तानि सर्वाण्यपि अधिकृत्य अद्य भवतां कृते विस्तरेण एतत् सर्वं प्रतिपादयामि। जागरूकतया शृण्वन्तु। अधुना पाठस्य आरम्भः क्रियते। तत्र द्वन्द्वसमासः, समासेषु द्वन्द्वसमासः अन्यतमः भवति। उभयपदार्थप्रधानत्वात् स एव अन्यसमासापेक्षया विशिष्टः। तद्विधायकं सूत्रं भवति चार्थे द्वन्द्वः इति। अनेकमन्यपदार्थे इति सूत्रात् अनेकमिति अत्रापि अनुवर्तते। सुबान्मन्त्रिते पराङ्गवत्स्वरे इति सूत्रात् सुप् इत्यनुवर्तते। चार्थेषु अनेकं सुबन्तं समर्थेन सह समस्यते इति इत्यर्थः। इदानीं चार्थाः के इति द्रष्टव्यं। तत्र चार्थाः समुच्चय अन्वाचय इतरेतरयोगः समाहाराश्च इति अनया रीत्या चार्थाः वर्तन्ते। तत्र समुच्चयो नाम परस्परनिरपेक्षस्य अनेकस्य एकस्मिन् अन्वयः समुच्चयः इत्युच्यते। उदाहरणं भवति ईश्वरं गुरुं च भजस्व। अत्र ईश्वरं गुरुं च भजस्व इत्यत्र स्वतन्त्राणां पदानां मध्ये परस्परं निरपेक्षा यत्र वर्तते तादृशानां पदानां समानक्रियान्वये समुच्चयः। तस्मात् प्रकृत उदाहरणे गुरोः ईश्वरसापेक्षत्वं न तु ईश्वरस्य गुरोः सापेक्षत्वं। तत्र चकारार्थस्य सम्बन्धभावात् अतः परस्परनिरपेक्षत्वम् अस्त्येव। एवञ्च ईश्वरं च भजस्व गुरुं च भजस्व इति वाक्यद्वयं तत्र पर्यवस्यति। अन्वाचयो नाम अन्यतरस्य आनुषङ्गिकत्वेन अन्वयः अन्वाचयः इति। यत्र अन्यतरस्य पदस्य एकस्मिन् क्रियापदे आनुषङ्गिकत्वेन नाम परार्थप्रवृत्तिविषयत्वेन अन्वयः, इतरस्य तु पदस्य अन्यस्मिन् क्रियापदे उद्देश्यत्वेन अन्वयः भवति, तत्र अन्वाचयः इत्युच्यते। उदाहरणमस्ति भिक्षामट गां च आनय। भिक्षामट तदा गौः सङ्गता चेत् तामप्यानय न तु गवानयने विशिष्य तत्र विधेयः भवति। एवञ्च भिक्षाटनकरणवेलायां गौः सङ्गता नाम लब्धा चेत् गवानयनमपि क्रियताम्। तत्तु प्रधानं नास्ति, भिक्षाटनमेव तत्र प्रधानमस्ति, गवानयनं तु आनुषङ्गिकम् इति स्पष्टमेव। इतरेतरयोगः, इतरेतरयोगो नाम मिलितानाम् अन्वयः। परस्पर अपेक्षितानां समुदितानाम् एकस्मिन् क्रियापदे अन्वयः यत्र भवति तत्र इतरेतरयोगः इत्युच्यते। धवश्च खदिरश्च, अत्र परस्पर साहित्य सूचनाय एव चकारद्वयस्य प्रयोगः। अनन्तरं समाहारः, समाहारो नाम समूहः परस्पर साहित्यरूपः इत्यर्थः। यथा संज्ञापरिभाषयोः समूहः संज्ञापरिभाषं, तत्र इतरेतरयोगद्वन्द्वे साहित्यं नाम द्रव्यविशेषणं। यथा धवखदिरौ छिन्दी इत्यत्र समुदितौ क्रियायाम् अन्वयं प्राप्नुतः, समाहारद्वन्द्वे तु समूहो विशेषणं यथा संज्ञापरिभाषमिति। अत्र चकारस्य चतुर्षु अर्थेषु वर्तमानस्य सर्वत्रार्थे द्वन्द्वसमासः नैव भवति। समुच्चये ईश्वरं च गुरुं च भजस्व इत्यादौ ईश्वरगुरुपदयोः क्रियायाम् अन्वयः भवति, न तु परस्परं तयोः अपेक्षा वर्तते। एवञ्च निरपेक्षत्वात् एकक्रियायाम् अन्वयः अस्ति, तथापि निरपेक्षत्वात् तत्र समासस्तु नैव विधीयते। अन्वाचयेपि पदानां परस्परम् अन्वयाभावात् क्रियया सह एव सम्बन्धात् न समासः। यथा भिक्षामट गां च आनय इत्यादौ भिक्षागवोः अटने आनयने च क्रमेण परस्परनिरपेक्षयोरेव चार्थयोः अन्वयः। अतः परस्पर अन्वयाभावादेव सामर्थ्याभावात् अत्रापि समासः नास्ति। इतरेतरयोगसमाहारयोः अर्थयोः परस्परसाहित्यस्य सत्वात् समर्थत्वेन द्वन्द्वसमासः भवति इति लभ्यते। एवञ्च इतरेतरयोगसमाहाररूपचार्थे वर्तमानम् अनेकं सुबन्तं समर्थेन सह समस्यते, सः समासः द्वन्द्वसमासः इत्युच्यते। इतरेतरयोगद्वन्द्वे उदाहरणम् अस्माभिः उक्तमासीत् धवखदिरौ छिन्दी इति। तत्र धवश्च खदिरश्च इति विग्रहः। धवशब्दः वृक्षविशेषवाची, खदिरशब्दोऽपि प्रसिद्धः एव वृक्षविशेषवाची। तौ समुदितौ इत्यर्थे मिलितानाम् अन्वयः अस्ति इति अत्र इतरेतरयोगद्वन्द्वसमासः। समासे च शब्दप्रयोगाभावेपि एकार्थीभावसामर्थ्यमहिम्ना चार्थः लभ्यते। समाहारस्य उदाहरणं संज्ञापरिभाषमिति पूर्वं सूचितं, तत्रापि प्रक्रियां किञ्चित् पश्यामः। अत्र
प्रक्रियादर्शनात् प्राग् संज्ञा च परिभाषा च इत्यनयोः समाहार इत्यर्थे प्रकृतसूत्रेण द्वन्द्वसमासः समाहारस्य एकता नपुंसकता च इति विशेषः वर्तते। अत्रापि समासे च शब्दप्रयोगाभावेपि एकार्थीभावमहिम्ना चार्थलाभः इति विवेकः। तत्र संज्ञा च परिभाषा च संज्ञापरिभाषा इत्यत्र एकार्थीभावमहिम्ना चार्थलाभः भवति। अस्मिन् चार्थे द्वन्द्व इति सूत्रे अनेकमिति पदम् अनुवर्तमानं सत् अनेकसुबन्तानां विषये द्वन्द्वं सम्पादयति। उदाहरणं भवति होत्र पोत्र नेष्टोद्गातारः इति। नाम अनेकेषां पदानामपि द्वन्द्वः भवति इति। तत्र बहुव्रीहि स्तूक्त एव अनेकेषाम्, अत्र अनेकेषां द्वन्द्वः भवति इति सूच्यते। होत्र पोत्र नेष्टोद्गातारः इति अत्र होता च पोता च नेता च उद्गाता च इत्यर्थे इतरेतरयोगद्वन्द्वः। आनङ्कृतो द्वन्द्वे इति सूत्रेण उत्तरपदे परे आनङ्गादेशः। अत्र नेष्ट्रशब्दस्यैव उत्तरपदपरकत्वं नान्यस्य इत्यतः तस्यैव आनङ्गादेशः क्रियते। तस्मात् होत्र पोत्र नेष्टोद्गातारः इति रूपं सिद्ध्यति। होता पोता नेष्टोद्गातारः इति प्रयोगविषये तु बहूनां द्वन्द्वः न कर्तव्यः, किन्तु द्वयोः द्वन्द्वः होता च पोता च इत्यर्थे प्रथमं द्वन्द्वसमासे होता पोतारौ इति जाते, नेष्टा च उद्गाता च इत्यर्थे नेष्टोद्गातारौ इति जाते। द्वयोः द्वन्द्वे होता पोता च नेष्टोद्गाता च इत्यर्थे होता पोता शब्दस्य उत्तरपदपरकत्वेन आनङ्गादेशे कृते होता पोता नेष्टोद्गातारः इति रूपं भवति इति एतावता सामान्यतया अस्माभिः ज्ञातं नाम द्वन्द्वसमासविषये। अधुना द्वन्द्वसमासे कानिचन कार्याणि उक्तानि वर्तन्ते। तत्र पूर्वप्रयोगनियमव्यवस्था आदौ उक्ता, तत् किञ्चित् पश्यामः। नाम परप्रयोगः पूर्वप्रयोगः कस्य कर्तव्यम् इत्यादिकं तत्सर्वम् अधुना पश्यामः वयं क्रमेण। तत्र सूत्रमस्ति राजदन्तादिषु परम्। राजदन्तादिषु परम् इत्युक्ते अनेन सूत्रेण परं प्रयोगः नियम्यते। राजदन्तादयः षष्ठीतत्पुरुषसमासाः, किन्तु विश्वक्सेन अर्जुन इत्यादि द्वन्द्वसमासप्रयोगाः अपि अस्मिन् गणपाठे साधवः उपदिष्टाः। नाम राजदन्तादि गणस्तावत् तत्पुरुषे अस्ति चेदपि तत्र द्वन्द्वसमासघटिताः केचन विश्वक्सेनार्जुन इत्यादि प्रयोगाः तत्र उक्ताः वर्तन्ते। अतः द्वन्द्वसमासकार्यमिदम् अत्र अर्जुनशब्दस्य परं प्रयोगः करणीयः इति नियम्यते। अन्यथा तस्य अजादित्वात् अदन्तत्वाच्च अजाद्यदन्तमिति सूत्रेण पूर्वप्रयोगः स्यात्। तथैव जायापति इत्यादि प्रयोगाः अस्मिन् गणे पठिताः। उदाहरणं जाया च पतिश्च इत्यर्थे जायासु पतिसु इति अलौकिक विग्रहे चार्थे द्वन्द्व इति सूत्रेण समासे प्रातिपदिकसंज्ञायां विभक्तिलुकि पतिः समास एव इति सूत्रेण घिसंज्ञायां द्वन्द्वे घि इति सूत्रेण पतिशब्दस्य पूर्वं प्रयोगे प्राप्ते अनेन सूत्रेण निपातनात् परं प्रयोगे कृते जायापति इति जायते। स्वादिकार्येषु कृतेषु जायापति इति रूपं सिद्ध्यति। धर्मादिशब्दानां विषये अयं नियमः नास्ति इति विशेषः अर्थधर्मौ धर्मार्थौ इति यदा कथञ्चित् प्रयोक्तुं शक्यते। एवं द्वन्द्वे घि इति एतावता तावत् परनिपातविषये उक्तम्। अधुना पूर्वनिपातः कस्य कर्तव्यमिति सूच्यते। द्वन्द्वे घि इति सूत्रेण पूर्वं प्रयोक्तव्यम् इति शेषः। द्वन्द्वे नाम घिसंज्ञकः, द्वन्द्वसमासे यः घिसंज्ञकः शब्दः भवति तस्य पूर्वप्रयोगः क्रियते, यथा हरिहरौ इत्यादि। तत्र हरिहरौ इत्यत्र हरिशब्दस्य घिसंज्ञा वर्तते इति हेतोः तस्य पूर्वनिपातः। एवं यत्र अनेकघिसंज्ञकानां शब्दानां द्वन्द्वसमासप्राप्तिः भवति तत्र एकस्य घिसंज्ञकस्य पूर्वं प्रयोगः इति नियमः। शेषस्य तु शेषस्य घिसंज्ञकस्य पूर्वनिपातविकल्पः। यथा हरिहरगुरवः, तत्र हरिश्च हरश्च गुरुश्च, तत्र हरिशब्दः गुरुशब्दश्च घिसंज्ञकः। तत्र पूर्वनिपातः कस्य कर्तव्यः इत्युक्ते एकस्य तु नित्यं भवति। हरिहरगुरवः हरिगुरुहराः इति अनया रीत्या तत्र प्रयोगे भेदः दृश्यते। भवद्भिः स्पष्टतया ज्ञातुं च शक्यते अनेन। अजाद्यदन्तमिति अन्यदेकं सूत्रमस्ति। द्वन्द्वसमासे अजादिपदं तथा ह्रस्वाकारान्तं च यत्पदं तस्य पूर्वं प्रयोगः करणीयः, यथा ईशकृष्णौ। तत्र ईशकृष्णौ इत्यत्र ईशश्च कृष्णश्च इत्युक्त्वा तत्र ईश शब्दः भवति अजादि, अतः तस्य पूर्वनिपातः क्रियते।
कृष्णशब्दः ह्रस्वकारान्तः यद्यपि तथापि तस्य अजादित्वाभावात् पूर्वनिपातः नास्ति। यत्र घिसंज्ञः वर्णः अजादि ह्रस्वकारान्तश्च वर्णः वर्तते तत्र तदा अजान्ददन्त्यस्यैव पूर्वप्रयोगः, यथा इन्द्राग्नि इति। तत्र अजादि अदन्तस्य इत्युक्ते अदन्तः भवति अत्र इन्द्रशब्दः। अत्र इन्द्रश्च अग्निश्च इत्यर्थे द्वन्द्वसमासे कृते द्वन्द्वे घि इति सूत्रेण घिसंज्ञकस्य पूर्वनिपाते प्राप्ते तं प्रबाद्यः अनेन सूत्रेण अजादिरस्वाकारान्तश्च यत् समासघटकं पदं तस्य इन्द्रशब्दस्य पूर्वप्रयोगः। अन्यत् सूत्रं भवति पूर्वपदविषयकम् अल्पाच्तरम् इति। अल्पः नाम अल्पसंख्यः, अच् यस्य तदल्पाच् तदेव अल्पाच्तरम्। द्विवचन विभज्योपपदे इत्यादि सूत्रेण तरप्रत्ययः द्वित्वे अर्थे एव प्रसिद्धः। अत्र तु तादृशप्रयोगाभावेऽपि निपातनात् तरप्रत्ययः। द्वन्द्वसमासघटकयोः पदयोः यत् अल्पतराच्कं वर्तते, यत्र अल्पसंख्याकाः अचः भवन्ति, तस्य पूर्वं प्रयोगः कर्तव्यः इति नियमः। यथा शिवकेशवौ, तत्र शिवकेशवौ इत्यत्र शिवशब्दे अच् द्वयं वर्तते, नाम द्वौ अचौ, केशवशब्दे तु त्रयः अचः, तस्मात् द्व्यच्कः भवति शिवशब्दः, तस्य पूर्वनिपातः अल्पाच्तरम् इत्यनेन। ऋतुविषये नक्षत्राणां विषये च वार्तिककारेण अस्य नियमस्य निषेधः कृतः, नाम हेमन्त शिशिर वसन्ताः इत्यादि। अत्र तदानुपूर्व्या एव प्रयोगः कर्तव्यः। लघ्वक्षरं पूर्वम् इति वार्तिकं भवति, तद्घटितमेव। द्वन्द्वसमासघटकयोः पदयोः यत् लघ्वक्षरयुतं भवति पदं तत्पूर्वं प्रयोक्तव्यं। यथा कुशकाशं, तत्र कुशकाशम् इत्यत्र लघ्वक्षरम् अस्ति, पूर्वम् उकारः ह्रस्व उकारः वर्तते, काशम् इत्यत्र तु आकारः दीर्घः भवति। एवम् अन्यद्वार्तिकं भवति अभ्यरहितञ्च। अभ्यरहितं नाम पूजितम्। एवञ्च वार्तिकमिदं तत्र किं करोति इत्युक्ते द्वन्द्वसमासघटकयोः पदयोर्मध्ये एकं पदं लघ्वक्षरयुतं तथा अन्यत् अभ्यरहितं श्रेष्ठं भवति चेदपि तयोः अभ्यरहितस्यैव पूर्वप्रयोगः कर्तव्यः। लघ्वक्षरयुतम् अस्ति चेदपि अभ्यरहितस्यैव पूर्वप्रयोगः इति नियमं करोति वार्तिकमिदम्। एतद् वार्तिकबलादेव वाक्यपदीयम् इत्यादौ व्याकरणशास्त्रे अभ्यरहितत्वद्योतनाय वाक्यस्यैव पूर्वं प्रयोगः कृतः। तत्र वाक्यञ्च पदञ्च वाक्यपदीयं, तत्र तदधिकृत्य कृतग्रन्थः वाक्यपदीयमिति। वाक्यपदे इति भवति, तत्र वाक्यपदीयम् इत्यत्र यतोहि वाक्यादेव अर्थबोधः जायते लोके इत्यादि कृत्य तत्र अभ्यरहितत्वं सूचितम्। एवमेव तापसपर्वतौ, अत्र पर्वतस्य स्थावरजन्मतया तापस्य तदपेक्षया अभ्यरहितत्वं बोध्यते इति हेतोः तापसपर्वतौ इति रूपं सिद्ध्यति। वर्णानाम् आनुपूर्वेण इति अन्यदेकं वार्तिकं वर्तते। तत्र वर्णानाम् इत्युक्ते वर्णशब्देन अत्र ब्राह्मणादिवर्णाः स्वीक्रियन्ते। तत्र ब्राह्मणादिवर्णवाचकपदानाम् आनुपूर्वेण प्रयोगनियमः इति। तत्र ब्राह्मण क्षत्रिय विट्शूद्राः इति अत्र अन्यनियमप्रसक्तिवारणं स्पष्टमेव। यथा अल्पाच्तरम् इति सूत्रवशात् विट्शूद्रान्यतरस्य पूर्वं प्रयोगः इति नियमः प्राप्तः, तथापि ब्राह्मणक्षत्रियविट्शूद्राः इति अनया रीत्या प्रयुज्यते। भ्रातुर्जायसः, तत्र भ्रातुर्जायस इत्यत्र भ्रातृवाचिनः यः द्वन्द्वः, तत्र जायान् यः भ्रातृवाची शब्दः तस्यैव पूर्वं प्रयोगः कर्तव्यः। यथा युधिष्ठिरार्जुनौ, अत्र अल्पाच्तरमिति सूत्रवशात् अर्जुनस्य पूर्वं प्रयोगः इति नियमः प्राप्तः। तं नियमं प्रबाध्य प्रकृतसूत्रेण जायसः पुत्रवाचकस्य पदस्य पूर्वं प्रयोगः कृतः। एतावता प्रयोगनियमः उक्तः। अधुना द्वन्द्वसमासे एकवद्भाव विषयकानि यानि सूत्राणि वर्तन्ते तानि वयं पश्यामः। एकवद्भावः, तत्र प्रथमं सूत्रं भवति द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् इति। तत्र प्राणितूर्यसेनाङ्गानाम् इति शब्दः द्वन्द्वगर्भितः षष्ठीतत्पुरुषः, नाम प्राणी च तूर्यश्च सेना च इत्यर्थे प्राणितूर्यसेनाः तेषाम् अङ्गं प्राणितूर्यसेनाङ्गं तेषां प्राणितूर्यसेनाङ्गानाम् इति शब्दः द्वन्द्वगर्भितः षष्ठीतत्पुरुषः। प्राणी च तूर्यश्च सेना च इत्यर्थे प्राणितूर्यसेनाः तेषाम् अङ्गं प्राणितूर्यसेनाङ्गं तेषां प्राणितूर्यसेनाङ्गानाम् इति अत्र विग्रहः वर्तते। अत्र अङ्गशब्दस्य द्वन्द्वान्ते श्रूयमाणतया प्रत्येकं सम्बन्धे प्राण्यङ्गे तुर्यङ्गे सेनाङ्गे च वर्तमानः द्वन्द्वसमासः इत्यर्थः भवति। प्राण्यङ्गादीनां यः द्वन्द्वः तत्र सः समासः एकवद् भवति इत्युक्तम्। यथा पाणिपादं, मार्दङ्गिकवैणिविकं,
रथिकाश्वारोहम्। अत्र प्रथम उदाहरणे द्वन्द्वसमासस्य नाम प्राण्यङ्गत्वात्, द्वितीय उदाहरणे तूर्याङ्गत्वात्, तृतीय उदाहरणे च सेनाङ्गत्वात् च एकवद्भावः विधीयते। समाहारद्वन्द्वे समाहारस्य एकत्वात् नपुंसकत्वाच्च तेनैव सिद्धे एकवद्भावविधानार्थं सूत्रकरणं व्यर्थं किल इति तु न चिन्तनीयं। तेनैव सिद्धे सति आरभ्यमाणः विधि नियमाय भवति इति कृत्वा एतेषां विषये द्वन्द्वः भवति चेत् स समाहार एव न तु विवक्षाधीन इतरेतरयोगो वा समाहारो वा इति। अनन्तरं द्वितीयं सूत्रं भवति जातिरप्राणिनां। प्राणिभिन्नानां जातिवाचिनां द्वन्द्वः एकवद्भवति। उदाहरणं धानाश्च षष्कुल्यश्च धानाशष्कुलि इत्यादि। अत्र धानानां षष्कुल्याश्च प्राणिभिन्नवाचकत्वात् अस्य उदाहरणं भवति। प्राणिवाचकास्तु जातिशब्दाः आनुपूर्वीक्रमेण द्रष्टव्याः, एकवद्भावोऽपि न भवति तत्र विक्षूद्राः। अत्र प्राणिभिन्नानां प्राणिसदृशानाम् इत्यर्थः पर्युदासात् लभ्यते। तेन प्राणिभिन्नानां गुणवाचकानामपि अयम् एकवद्भावः न भवति। रूपरसौ गमनाकुञ्चने इत्यादि उदाहरणं। जातेः प्राधान्याभावे अप्राणिवाचकानामपि एकवद्भावः न भवति। यत्र जातेः प्राधान्यं तत्रैव एकवद्भावः। तेन बदरक आमलकानि इत्यादि सिद्धं। क्षुद्रजन्तवः, क्षुद्रजन्तूनां समाहार एव द्वन्द्वे एकवद्भवति इति यथा उदाहरणमस्ति अत्र यूकालिक्षम्। अत्र यूकाश्च लिक्षाश्च इत्यर्थे समासे कृते एकवत्वं नपुंसकरस्वत्वं च। येषां च विरोधः शाश्वतिकः इत्यत्र विरोधो नाम सः अनवस्थानं वैरम् इति यावत्। तेन छायातपौ इत्यादौ अस्य अप्रवृत्तिरेव। शश्वदित्यव्ययं तत्र भवः इत्यर्थे शाश्वतिकः इति पदं भवति। येषां वैरं सर्वदा वर्तते तेषां समाहारद्वन्द्वे एकवद्भावः भवति। अहिनकुलम्। अत्र अहिनकुलयोः स्वभावतः वैरं सुप्रसिद्धमेव। देवासुराः इत्यादौ तु न अनेन एकवद्भावः वक्तुं शक्यः। तेषां विरोधस्य कदाचित्कत्वात् अमृतमथनादिकाले तु न विरोधः इति अनया रीत्या बोध्यम्। शूद्राणाम् अनिरवसितानां, तत्र निरवसितानाम बहिष्कृताः। अनिरवसितानां शूद्राणां द्वन्द्वः एकवद्भवति। तक्षायस्कारं, तक्षाणश्च अयस्कारश्च इत्यर्थे समासः। एतेषां त्रैवर्णिकभिन्नत्वरूपमेव शूद्रत्वं, न तु पात्रात् बहिष्कृतशूद्रत्वं तेषां विषये। पात्रात् बहिष्कृतशूद्रत्वं येषां भवति तेषां विषये तु नायमेकवद्भावः भवति। यथा चण्डालमृतपाः इत्यादौ। तेषां भुक्तपात्रादिकस्य शुद्ध्यापि न संस्कारः इति धर्मशास्त्रादौ स्पष्टमस्ति। एवं गवाश्वप्रभृतीनि च, गवाश्वादिगणः तत्र पठिताः शब्दाः यथा पठितं तथैव साधवः। अत्र क्वचित् एकवद्भावः नित्यं प्राप्तः, क्वचित् विकल्पेन प्राप्तः, क्वचित् न प्राप्तः। तत्र सर्वत्र निपातनं विधीयते। यथा गवाश्वम् इत्यत्र विभाषा वृक्षमृग तृणधान्य इत्यादि सूत्रेण विकल्पेन एकवद्भावः प्राप्तः, सः नित्यं विधीयते। विभाषा वृक्षमृग तृणधान्य व्यंजन पशु शकुन्य अश्व वडव पूर्वापराधरोत्तराणाम् इति सूत्रे वृक्षविशेष मृगविशेष तृणविशेषवाचीनां धान्यवाचीनां व्यंजनवाचीनां पशुवाचीनां शकुनिवाचीनां च यः द्वन्द्वः तथैव अश्ववडवा पूर्वापर अधरोत्तर इति द्वन्द्वश्च विकल्पेन एकवद्भवति। वृक्षविशेषे प्लक्षण्यग्रोधं प्लक्षण्यग्रोधाः, मृगविशेषे तु द्वन्द्वः रुरुपृषतं रुरुपृषताः, तृणविशेषे कुशकाशं कुशकाशाः। एवं व्रीहियवं व्रीहियवाः, दधिघृतं दधिघृते, गोमहिषं गोमहिषाः, शुकबकं शुकबकाः, अश्ववडम् अश्ववडवौ, पूर्वापरं पूर्वापरे अधरोत्तरम् अधरोत्तरे। अनया रीत्या अत्र उदाहरणानि ज्ञातव्यानि। विप्रतिषिद्धं चानधिकरणवाची, तत्र विप्रतिषेधो नाम विरोधः, सः अनवस्थारूपः एव। अत्र अद्रव्यवाची यदनेकं सुबन्धं द्वन्द्वसमासं प्राप्नोति तत्र एकवद्भावः विकल्पेन भवति इत्यर्थः। यथा शीतोष्णं शीतोष्णे, अत्रापि चार्थे द्वन्द्व इत्येव विकल्पे सिद्धे विरुद्धार्थानां पुनः विधानं विरुद्धार्थानां यदि भवति तर्हि अद्रव्यवाचिनामेव इति नियमार्थं तेन द्रव्यवाचिनां विरुद्धार्थानाम् इतरेतरे योग एव भवति। तस्मात् शीतोष्णे उदके स्तः इत्यादौ एवं
न दधि पयादीनि दधिपयादिगण पठितानि एकवन्न भवन्ति यथा दधिपयसि इद्ध्वा बर्हिषि ऋक्समासे इत्यादि उदाहरणानि अधिकरणे एतावत्वे च तत्र अधिकरणं नाम द्रव्यं तस्य एतावत्वं नाम इयत्ता विशेषः तस्मिन् द्वन्द्वसमासे एकवद्भावः न भवति यथा दशदन्तोष्ठाः अत्र द्रव्यभूतानां संख्यावगमात् समस्यमानपदार्थस्य इयत्ता विशेषे पदान्तरसमभिव्याहारगम्ये एकवद्भावः न भवति। अधुना द्वन्द्वसमासे ये आदेशाः उक्ताः तेषां विषये कथयामः। आनङ्कृतो द्वन्द्वे तत्र आनङ्कृतो द्वन्द्वे इत्यत्र विद्यायोनिसम्बन्धवाचिनां ऋदन्तानां द्वन्द्वे आनङ्गादेशः भवति उत्तरपदे परे। होता पोतारौ मातापितरौ इत्यादि। देवताद्वन्द्वे च देवताद्वन्द्वे नाम देवताद्वन्द्वे उत्तरपदे पूर्वपदस्य आनङ्गादेशः भवति यथा मित्रावरुणौ ईदग्नेः सोमवरुणयोः इति अन्यत् सूत्रं तत्र अग्नेः ईकारादेशः भवति सोमवरुणपदयोः उत्तरपदयोः परयोः यथा अग्निशोमौ अग्निवरुणौ इति अत्र प्रक्रिया वर्तते। अग्निश्च सोमश्च इत्यर्थे अग्नि सु सोमसु इत्यवस्थायां चार्थ्यद्वन्द्व इति सूत्रेण समासे प्रातिपदिकसंज्ञायां विभक्ति लुकि अग्निसोम इति जाते ईदग्नेः सोमवरुणयो इति सूत्रेण समासस्थस्य अग्निपदस्य ईकारादेशे षत्वे च अग्निशोमो इति रूपम्। अनन्तरम् ईद्वृद्धौ इति सूत्रमस्ति तत्र वृद्धिवर्णवति उत्तरपदे अग्नेः इदादेशः भवति देवताद्वन्द्वे यथा अग्निमारुतं कर्म अग्निवारुणम् इति। अनेन सूत्रेण अग्निशब्दान्तस्य इकारादेशः विधीयते तत् अनावश्यकम् इति न चिन्तनीयं। कुतः अस्येदं प्रयोजनं यद् अग्निशब्दस्य समासे वर्तमानस्य पूर्वसूत्रेण ईत्वे प्राप्ते तद्बाधनपूर्वकम् इकारस्य स्थाने इकारः विधीयते। दिवो द्यावा इति सूत्रेण देवता द्वन्द्वसमासे दिक्शब्दस्य द्यावा इत्यादेशः भवति। उदाहरणं द्यावा भूमि। दिवसश्च संज्ञायां दिवशब्दस्य दिवसादेशः द्यावा आदेशश्च उत्तरपदे परे। उदाहरणं दिवस पृथिव्यौ द्यावा पृथिव्यौ इत्यादि। मातरपितरौ उदीचां मते मातरपितरौ इति रूपं भवति अन्यत्र मातापितरौ इति। अत्र उदाहरणस्य विशेषः वर्तते। माता च पिता च इति लौकिकविग्रहे वाक्ये चार्थे द्वन्द्व इति सूत्रेण समासे प्रातिपदिकसंज्ञायां विभक्ति लुकि मातृशब्दस्य पूर्वं प्रयोगे कृते प्रकृतसूत्रेण अरङ् इत्यादेशः निपात्यते तत्र मातरपितरौ इति रूपं भवति अरङ् इति। इदम् उदिचां मते एव। अन्येषां मते तु आनङ्कृतो द्वन्द्वे इति सूत्रेण मातृशब्दस्य आनङ्गादेशः क्रियते तदानीं मातापितरौ इति रूपं भवति। एकशेषे कृते तु पितरौ इति रूपं भवति। एवञ्च अत्र माता च पिता च इति विग्रहे रूपत्रयं सम्पन्नं। मातरपितरौ इति यदा अरङ् विधीयते तदानीं मातरपितरा उदीचाम् इति सूत्रेण आनङ्कृतो द्वन्द्वे इति सूत्रेण यदा आनङ् विधीयते तदानीं मातापितरौ इति रूपं। यदा एकशेषः भवति तदानीं तु पितरौ इति रूपम्। अधुना द्वन्द्वसमासे समासान्ताः प्रत्ययाः केचन उक्ताः। द्वन्द्वात् चुदशहान्तात् समाहारे इति सूत्रेण चु नाम चवर्गः दकार शकार हकारान्तात् द्वन्द्वसमासः समाहारे अर्थे टच् प्रत्ययः भवति इत्यर्थः तत्र। एवं चवर्गे नाम वाक्च त्वक्च वाक्त्वचम् इति। अत्र त्वच् इति प्रातिपदिकं त्वक्च सृक्च त्वक्सृजम् इति अत्र सृज् इति प्रातिपदिकं। दकारस्य उदाहरणं भवति शमीदृषदं। शकारस्य उदाहरणं भवति वाक्त्विषं। हकारस्य उदाहरणं भवति छत्रोपाहनम् इति। एवञ्च द्वन्द्वात् चुदशहान्तात् समाहारे इति सूत्रेण तत्र समाहारे वाच्ये द्वन्द्वसमासात् टच् प्रत्ययः विहितः। छत्रञ्च उपानहश्च इत्यनयोः समाहार इत्यर्थे समाहारद्वन्द्वे कृते समासत्वात् प्रातिपदिकत्वं ततः सुब्लुकि प्रकृतसूत्रेण टच् प्रत्यये कृते छत्रोपानः इति जाते एकवद्भावे सनपुंसकमिति सूत्रेण नपुंसकत्वे कृते रूपमिदं भवति। एवं रूपेण द्वन्द्वसमासविधायकानि सूत्राणि उक्तानि। तत्र एकवद्भावः कथं भवति तन्निरूपितं। तत्र तथैव तत्र आदेशाः इत्युक्ते समासान्तप्रत्ययाः तेपि उक्ताः। अधुना एतावता अयं पाठः भवतां कृते यः पाठितः सर्वस्यापि सारः पुनः उच्यते। तत्र चार्थे द्वन्द्व इति सूत्रेण अत्र द्वन्द्वसमासः विधीयते खलु। तत्र अनेकमिति अनुवर्त्य
यथा अनेकं सुबन्तम् अन्यपदार्थे वर्तमानं समस्यते तदानीं बहुव्रीहि भवति तद्वदत्रापि चार्थे द्वन्द्व इत्युक्ते चार्थे चार्थाः चत्वारः भवन्ति तदपि अस्माभिः उक्तं नाम चार्थाः इत्युक्ते समुच्चय अन्वाचय इतरेतरयोगः समाहारश्च इति तत्र समुच्चयः इत्युक्ते निरपेक्षितस्य अनेकस्य एकस्मिन् अन्वयः समुच्चयः इत्युच्यते। ईश्वरं गुरुं च भजस्व इत्यत्र किमस्ति इत्युक्ते ईश्वरस्य नाम ईश्वरपदस्य गुरुपदस्य सापेक्षत्वं नास्ति गुरुपदस्य ईश्वरपदस्य च परस्परं सापेक्षत्वं नास्ति एवञ्च निरपेक्षस्य अनेकस्य तत्र एकत्र क्रियायाम् अन्वये सत्यपि सामर्थ्याभावात् यतोहि परस्परम् उभयोः अपेक्षा नास्ति तस्मात् सामर्थ्याभावात् समासः न भवति अस्मिन्। एवमेव अन्वाचयः अन्वाचयः नाम अन्यतरस्य आनुषङ्गिकत्वेन अन्वयः भिक्षामट गां च आनय इति भिक्षाम् अट गां च आनय इत्यत्र मुख्यं भवति नाम प्रधानं भवति भिक्षाटनं गवानयनं तु आनुषङ्गिकतया तत्र विधीयते नाम अत्र उद्देश्यविधेयभावेन यदा अन्वयः क्रियते तदानीं भिक्षाम् उद्दिश्य तत्र गवानयनं विधीयते चेदपि गवानयनं तावत् आनुषङ्गिकम् अस्ति। यदा भिक्षाटनवेलायां यदि गौः लब्धा सङ्गता चेत् आनीयताम् तत्र निर्बन्धः नास्ति इति। एवञ्च अत्रापि असामर्थ्याभावात् यतोहि भिक्षामट गां च आनय परस्परं तावत् उभयोः तत्र अपेक्षा एव नास्ति इति हेतोः तत्रापि समासस्य अभावः। अवशिष्टौ द्वौ वर्तेते नाम चार्थाः चत्वारः भवन्ति तत्र द्वयोः तावत् समासः न भवति द्वयोः भवति तत्तावत् इतरेतरयोगः समाहारश्च। इतरेतरयोग इत्युक्ते परस्परं मिलितानाम् अन्वयः यथा धवखदिरौ छिन्दी धवखदिरौ छिन्दी इत्यत्र धवश्च खदिरश्च इत्यत्र साहित्यरूपं यद्वर्तते तत् चकारद्वयेन सूच्यते तस्य छेदक्रियायाम् अन्वयः भवति तत्र उभयोः परस्पर सापेक्षत्वम् अस्ति तस्माद् एकार्थीभावमहिम्ना तत्र चकाराभावेपि तत्र समासः भवति धवः खदिरः छिन्दी इति धवखदिरौ छिन्दी इत्यत्र। एवमेव चतुर्थः भवति समाहारः समाहारो नाम समूहः तत्र समाहारो नाम समूहः इत्युक्ते तत्र उदाहरणं भवति संज्ञा परिभाषं संज्ञा च परिभाषा च संज्ञा परिभाषम् अत्रापि एकार्थीभावमहिम्ना चकारः न प्रयुज्यते चेदपि तत्र समासः भवत्येव इति एतत् सर्वं चार्थविषये निरूपितं। तत्र पुनः तत्र प्रकृते इत्युक्ते अनेकम् अन्यपदार्थे इति सूत्रात् अनेकमिति पदं चार्थे द्वन्द्व इत्यत्र अनुवर्तते तस्मात् चार्थे द्वन्द्व इति उभयपदार्थप्रधानः भवति खलु तत्रापि अनेकेषां पदानां परस्परं चार्थे वर्तमानानां तत्र यदा समासः विधीयते तस्य संज्ञा उक्ता द्वन्द्व संज्ञा इति तत्र अनेकेषां भवति इत्यत्र उदाहरणं होतृपोतृ नेष्टोद्गातारः इति रूपं तत्र होता च पोता च नेष्ट उद्गाता च होतृपोतृ नेष्टोद्गातारः इति तत्र इतोपि तत्र विशेषः उक्तः आसीत् नाम आनङ्कृतो द्वन्द्वे इति सूत्रेण देवताद्वन्द्वे च इति सूत्रेण तत्र यदा आनङ् विधीयते तस्मिन् समये द्वयोः नाम उत्तरपदं यत्र वर्तते तस्यैव उत्तरपदम् इत्युक्ते पूर्वपदस्य उत्तरपदे परतः पूर्वपदस्य आनङ् विधीयते इत्युक्तौ होतृपोतृनेष्टा इति नाम नेष्टृ इति यद्वर्तते तत्र तस्यैव पूर्वपदत्वम् उद्गाता इति उत्तरपदम् आधारीकृत्य तस्मात् तत्र एकत्रैव आनङ् जायते। यदा तु द्वयोः कृत्वा समासः क्रियते नाम होता च पोता च होता पोतारौ नेष्टा च उद्गाता च नेष्टोद्गातारौ एवं उक्त्वा होता पोतारौ च नेष्टोद्गातारौ च होता पोता नेष्टोद्गातारः इति अनया रीत्या अन्यत्रापि आनङ् सम्भवति होत्रपोत इति अनया रीत्या। अस्तु तत्र अनेकं सुबन्तं चार्थे विद्यमानं
समस्यते तस्य द्वन्द्वसमाससंज्ञा विहिता इति एतावता अनेन सूत्रेण अनेन उदाहरणेन इतोपि स्पष्टं जातं। ततः परं तत्र विद्यमानानि कानिचन कार्याणि वर्तन्ते, यथा परनिपातप्रयोगः पूर्वनिपातप्रयोगः किं भवति इति तद्विषये सूत्राणि वार्तिकानि च वर्तन्ते। तत्र परनिपातविषये राजदन्तादिषु परम् इति उक्तम् एकं सूत्रं। तत्र राजदन्तादिगणः यद्यपि तत्पुरुषे भवति, तथापि तत्रैव विश्वक्सेन अर्जुन इत्यादि शब्दाः नाम द्वन्द्वसमासघटिताः अपि तत्र पठिताः, तस्मात् ते साधवः। अतः तत्र परनिपातः भवति अर्जुनशब्दस्य, विश्वक्सेनार्जुनौ इति इत्यत्र। एवमेव द्वन्द्वे घीः, द्वन्द्वे घी इति घीसंज्ञकस्य द्वन्द्वे तावत् घीसंज्ञकस्य पूर्वनिपातः भवति। हरिहरगुरवः इत्यादि स्थलेषु तत्र नाम हरिहरौ इति उदाहरणं वर्तते। एवम् अभ्यर्हितञ्च अल्पाच्तरम्, अनया रीत्या बहूनि उदाहरणानि सन्ति। तत्र वर्णानुपूर्वेण इत्यादि रीत्या तत्र बहूनि सूत्राणि वर्तन्ते, यैः सूत्रैः तत्र पूर्वनिपातविषये उक्तं, परनिपातविषये च उक्तं। ततः एकवद्भावविषयकं प्रकरणं वर्तते। एकवद्भावविषयकप्रकरणे जातिरप्राणिनाम् इत्यादि रीत्या तत्र सूत्राणि उक्तानि, द्रव्यानधिकरणवाचिन इत्यादि रीत्या अन्यानि सूत्राणि वर्तन्ते। तत्र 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 तत्तत् सूत्रेण नाम तेन तेन सूत्रेण तावत् तत्र एकवद्भावः विधीयते, क्वचित् एकवद्भावः निषिध्यते इत्यादि रीत्या तत्र व्यवस्था कल्पिता वर्तते। अन्ते समासान्ताः यथा द्वन्द्वाच्युतशहान्तात् समाहारे वाक्त्वचम् इत्यादि स्थलेषु तत्र समासान्तः टच् भवति इति एतत् सर्वं विस्तरेण अस्माभिः पठितं, भवद्भिः सम्यक् अवगतम् इति मन्ये। शुभमस्तु।